प्रार्थयामि नमस्करोमि सर्वोपचारान् समर्पयामि। काले वर्षतु पर्जन्यः पृथिवी भक्ष्यशालिनी देशोऽयं गोपरहितः सज्जनाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पुत्रिणः अधनाः स्वदनाः सन्तु जीवन्तु शरदां शतं सर्वेऽपि सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात् लोकाः समस्ताः सुखिनो भवन्तु। लोकनाथं लोकेशं लोकनाथं हरि नीलवर्णं पीतवस्त्रं शिवत्सपरिभूषितं गोविन्दं लोकलानन्दं ब्रह्मादेवविभूषितं शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मी च प्रसन्ना मम सर्वदा लक्ष्मी।